श्रीकृष्णजन्मस्तुतिः। केशवं केशिमथनम् वासुकीर्नागसायिनम् रासक्रीडाविलासाढ्यम् कृष्णं वन्दे जगद्गुरुम्। नारायणं नरहरिम् नारदादिभिरर्चितम् तारकं भवबन्धानाम् कृष्णं वन्दे जगद्गुरुम्। माधवं मथुरावासम् भूधरोद्धारकं विभुम् आधारं सर्वभूतानां कृष्णं वन्दे जगद्गुरुम्। गोविन्दमिन्दुवदनम् श्रीवन्द्यचरणाम्बुजम् नवीन्दीवरसङ्कासम् कृष्णं वन्दे जगद्गुरुम्। विष्णुमुष्णीषभूषाढ्यम् जिष्णुदानवमर्दनम् तृष्णाभयप्रभेत्तारम् कृष्णं वन्दे जगद्गुरुम्। मधुसूदनं विधिनुतम् बुधमानसवासितम् दधिचूरं महाभागम् कृष्णं वन्दे जगद्गुरुम्। त्रिविक्रमं त्रिलोकेशम् भवदादिविजयर्ज्ञुतम् कविं पुराणपुरुषम् कृष्णं वन्दे जगद्गुरुम्। वामनं श्रीमदाकारम् कामितार्थफलप्रदम् रामानुजं सामलोलम् कृष्णं वन्दे जगद्गुरुम्। श्रीधरं श्रीधरानुतम् राधेयाद्यैर्नुतम् हरिम् राधाविडम्बनासक्तम् कृष्णं वन्दे जगद्गुरुम्। हृषीकेशं विषावासम् विशदम् भवरोगिणाम् तुषाराद्रिसुतावन्द्यम् कृष्णं वन्दे जगद्गुरुम्। पद्मनाभं पद्मनेत्रम् पद्माहितपद्मबम्भरम् अध्यात्ममुरलीलोकम् कृष्णं वन्दे जगद्गुरुम्। दामोदरं श्यामलाङ्गम् सोमसूर्यविलोचनम् चामीकराम्बरधरम् कृष्णं वन्दे जगद्गुरुम्। सङ्कर्षणं वेङ्कटेशम् ओङ्काराकारमव्ययम् शङ्खचक्रगदापाणिम् कृष्णं वन्दे जगद्गुरुम्। वासुदेवं व्यासनुतम् भासुराभरणोज्ज्वलम् दासपोषणसंसक्तम् कृष्णं वन्दे जगद्गुरुम्। प्रद्युम्नमाम्नानमयनम् सद्योतनमयार्चितम् वैद्यनाथम् प्रपञ्चास्यम् कृष्णं वन्दे जगद्गुरुम्। अनिरुद्धम् ध्रुवनुतम् शुद्धसङ्कलमव्ययम् शुद्धब्रह्मानन्दरूपम् कृष्णं वन्दे जगद्गुरुम्। नरोत्तमम् पुराणेशम् मुरदानववैरिणम् करुणावर्णावासम् कृष्णं वन्दे जगद्गुरुम्। अधोक्षजम् सुधालापम् भुवमानसवासिनम् आधिकानुग्रहम् रक्षम् कृष्णं वन्दे जगद्गुरुम्। नारसिंहम् दारुणास्यम् श्रीराम्बुधिनिकेतनम् वीराग्रीसरमानन्दम् कृष्णं वन्दे जगद्गुरुम्। अच्युतम् कच्छपाकार उज्ज्वलम् कुण्डलोज्ज्वलम् सच्चिदानन्दवीर्याढ्यम् कृष्णं वन्दे जगद्गुरुम्। जनार्दनम् घनाकारम् सनातनतमम् विभुम् विनायकपतिम् नाथम् कृष्णं वन्दे जगद्गुरुम्। उपेन्द्रनिन्द्रावरजम् कपीन्द्रनुतविग्रहम् कविम् पुराणपुरुषम् कृष्णं वन्दे जगद्गुरुम्। हरिं सुरासुरनुतम् दुरालोकदुरीक्षणम् परेशं मुरसंहारम् कृष्णं वन्दे जगद्गुरुम्। श्रीकृष्णं गोकुलावासम् साकेतपुरवासिनम् आकाशकालादिदृग्रूपम् कृष्णं वन्दे जगद्गुरुम्। कृष्णस्तोत्रम् चतुर्विंशे। एतत् सन्नागमगर्भितम् य पठेत् प्रातरुत्थाय सर्वपापैः प्रमुच्यते। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। केशवं केशिमथनम् वासुकेर्नागसायिनम् रासक्रीडाविलासाढ्यम् कृष्णं वन्दे जगद्गुरुम्। नारायणं नरहरिम् नारदादिभिरर्चितम् तारकं भवबन्धानाम् कृष्णं वन्दे जगद्गुरुम्। माधवं मथुरावासम् भूधरोद्धारकं विभुम् आधारं सर्वभूतानां कृष्णं वन्दे जगद्गुरुम्। गोविन्दमिन्दुवदनं श्रीवन्द्यचरणाम्बुजम् नवेन्दिवरसङ्कासम् कृष्णं वन्दे जगद्गुरुम्। विष्णुमुष्णीषभूषाढ्यम् जिष्णुदानवमर्दनम् तृष्णाभयप्रभेत्तारम् कृष्णं वन्दे जगद्गुरुम्। मधुसूदनं विधिनुतम् बुधमानसवासितम् दधिचूरं महाभागम् कृष्णं वन्दे जगद्गुरुम्। त्रिविक्रमं त्रिलोकेशम् भवदादिविजयर्नुतम् कविं पुराणपुरुषम् कृष्णं वन्दे जगद्गुरुम्। वामनं श्रीमदाकारम् कामितार्थफलप्रदम् रामानुजं सामलोलम् कृष्णं वन्दे जगद्गुरुम्। श्रीधरं श्रीधरानुतम् राधेयाद्यैर्नुतम् हरिम् राधाविडम्बनासक्तम् कृष्णं वन्दे जगद्गुरुम्। हृषीकेशं विषावासम् विशदम् भवरोगिणाम् तुषाराद्रिसुतावन्द्यम् कृष्णं वन्दे जगद्गुरुम्। पद्मनाभं पद्मनेत्रम् पद्माहितपद्मबम्भरम् अध्यात्ममुरलीलोतम् कृष्णं वन्दे जगद्गुरुम्। दामोदरं श्यामलाङ्गम् सोमसूर्यविलोचनम् चामीकराम्बरधरम् कृष्णं वन्दे जगद्गुरुम्। सङ्कर्षणं वेङ्कटेशम् ओङ्काराकारमव्ययम् शङ्खचक्रगदापाणिम् कृष्णं वन्दे जगद्गुरुम्। वासुदेवं व्यासनुतम् भासुराभरणोज्ज्वलम् दासपोषणसंसक्तम् कृष्णं वन्दे जगद्गुरुम्। प्रद्युम्नमाम्नानमयनम् सद्योतनमयार्चितम् वैद्यनाथं प्रपञ्चास्यम् कृष्णं वन्दे जगद्गुरुम्। अनिरुद्धं ध्रुवनुतम् शुद्धसङ्कलमव्ययम् शुद्धब्रह्मानन्दरूपम् कृष्णं वन्दे जगद्गुरुम्। नरोत्तमं पुराणेशम् मुरदानववैरिणम् करुणावर्णावासम् कृष्णं वन्दे जगद्गुरुम्। अधोक्षजं सुधालापम् भुवमानसवासिनम् आधिकानुग्रहं रक्षम् कृष्णं वन्दे जगद्गुरुम्। नारसिंहं दारुणास्यम् श्रीराम्बुधिनिकेतनम् वीराग्रीसरमानन्दम् कृष्णं वन्दे जगद्गुरुम्। अच्युतं कच्छपाकार उज्ज्वलं कुण्डलोज्ज्वलम् सच्चिदानन्दवीर्याढ्यम् कृष्णं वन्दे जगद्गुरुम्। जनार्दनं घनाकारम् सनातनतमं विभुम् विनायकपतिं नाथम् कृष्णं वन्दे जगद्गुरुम्। उपेन्द्रनिन्द्रावरजम् कपीन्द्रनुतविग्रहम् कविं पुराणपुरुषम् कृष्णं वन्दे जगद्गुरुम्। हरिं सुरासुरनुतम् दुरालोकदुरीक्षणम् परेशं मुरसंहारम्। कृष्णं वन्दे जगद्गुरुम्। श्रीकृष्णं गोकुलावासं साकेतपुरवासिनम् आकाशकालादिदृग्रूपं कृष्णं वन्दे जगद्गुरुम्। कृष्णस्तोत्रं चतुर्विंशे एतत् सन्नागमगर्भितम् य पठेत् प्रातरुत्थाय सर्वपापैः प्रमुच्यते। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। केशवं केशिमथनम् वासुकेर्नागशायिनम् रासक्रीडाविलासाढ्यम् कृष्णं वन्दे जगद्गुरुम्। नारायणं नरहरिं नारदादिभिरर्चितम् तारकं भवबन्धानां कृष्णं वन्दे जगद्गुरुम्। माधवं मथुरावासं भूधरोद्धारकं विभुम् आधारं सर्वभूतानां कृष्णं वन्दे जगद्गुरुम्। गोविन्दमिन्दुवदनं श्रीवन्द्यचरणाम्बुजम् नवेन्दिवरसङ्कासं कृष्णं वन्दे जगद्गुरुम्। विष्णुमुष्णीषभूषाढ्यं जिष्णुदानवमर्दनम् तृष्णाभयप्रभेत्तारम् कृष्णं वन्दे जगद्गुरुम्। मधुसूदनं विधिनुतं बुधमानसवासितम् दधिचूरं महाभागं कृष्णं वन्दे जगद्गुरुम्। त्रिविक्रमं त्रिलोकेशं भवदादिविजयर्ज्ञुतम् कविं पुराणपुरुषं कृष्णं वन्दे जगद्गुरुम्। वामनं श्रीमदाकारं कामितार्थफलप्रदम् रामानुजं सामलोलं कृष्णं वन्दे जगद्गुरुम्। श्रीधरं श्रीधरानुतं राधेयाद्यैर्नुतं हरिम् राधाविडम्बनासक्तं कृष्णं वन्दे जगद्गुरुम्। हृषीकेशं विषावासं विशदं भवरोगिणाम् तुषाराद्रिसुतावन्द्यम् कृष्णं वन्दे जगद्गुरुम्। पद्मनाभं पद्मनेत्रम् पद्माहितपद्मबम्भरम् अध्यात्ममुरलीलोतम् कृष्णं वन्दे जगद्गुरुम्। दामोदरं श्यामलाङ्गम् सोमसूर्यविलोचनम् चामीकराम्बरधरम् कृष्णं वन्दे जगद्गुरुम्। सङ्कर्षणं वेङ्कटेशम् ओङ्काराकारमव्ययम् शङ्खचक्रगदापाणिम् कृष्णं वन्दे जगद्गुरुम्। वासुदेवं व्यासनुतम् भासुराभरणोज्ज्वलम् दासपोषणसंसक्तम् कृष्णं वन्दे जगद्गुरुम्। प्रद्युम्नमाम्नानमयनम् सद्योतनमयार्चितम् वैद्यनाथं प्रपञ्चास्यम् कृष्णं वन्दे जगद्गुरुम्। अनिरुद्धं ध्रुवनुतम् शुद्धसङ्कलमव्ययम् शुद्धब्रह्मानन्दरूपम् कृष्णं वन्दे जगद्गुरुम्। नरोत्तमं पुराणेशम् मुरदानववैरिणम् करुणावर्णावासम् कृष्णं वन्दे जगद्गुरुम्। अधोक्षजं सुधालापम् भुवमानसवासिनम् आधिकानुग्रहं रक्षम् कृष्णं वन्दे जगद्गुरुम्। नारसिंहं दारुणास्यम् श्रीराम्बुधिनिकेतनम् वीराग्रीसरमानन्दम् कृष्णं वन्दे जगद्गुरुम्। अच्युतं कच्छपाकार उज्ज्वलं कुण्डलोज्ज्वलम् सच्चिदानन्दवीर्याढ्यम् कृष्णं वन्दे जगद्गुरुम्। जनार्दनं घनाकारम् सनातनतमं विभुम् विनायकपतिं नाथम् कृष्णं वन्दे जगद्गुरुम्। उपेन्द्रनिन्द्रावरजम्। कपीन्द्रनुतविग्रहम् कविम् पुराणपुरुषम् कृष्णम् वन्दे जगद्गुरुम् हरिम् सुरासुरनुतम् दुरालोकदुरीक्षणम् परेशम् मुरसंहारम् कृष्णम् वन्दे जगद्गुरुम् श्रीकृष्णम् गोकुलावासम् साकेतपुरवासिनम् आकाशकालादिदृग्रूपम् कृष्णम् वन्दे जगद्गुरुम्। कृष्णस्तोत्रम् चतुर्विंशे एतत् सन्नागमगर्भितम् या पठेत् प्रातरुत्थाय सर्वपापैः प्रमुच्यते। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। केशवं केशिमथनम् वासुकेर्नागसायिनम् रासक्रीडाविलासाढ्यम् कृष्णं वन्दे जगद्गुरुम्। नारायणं नरहरिं नारदादिभिरर्चितम् तारकं भवबन्धानां कृष्णं वन्दे जगद्गुरुम्। माधवं मथुरावासं भूधरोद्धारकं विभुम् आधारं सर्वभूतानां कृष्णं वन्दे जगद्गुरुम्। गोविन्दमिन्दुवदनं श्रीवन्द्यचरणाम्बुजम् नवेन्दिवरसङ्कासं कृष्णं वन्दे जगद्गुरुम्। विष्णुमुष्णीषभूषाढ्यम् जिष्णुदानवमर्दनम् तृष्णाभयप्रभेत्तारम् कृष्णं वन्दे जगद्गुरुम्। मधुसूदनं विधिनुतम् बुधमानसवासितम् दधिचूरं महाभागम् कृष्णं वन्दे जगद्गुरुम्। त्रिविक्रमं त्रिलोकेशम् भवदादिविजयर्ज्ञुतम् कविं पुराणपुरुषम् कृष्णं वन्दे जगद्गुरुम्। वामनं श्रीमदाकारम् कामितार्थफलप्रदम् रामानुजं सामलोलम् कृष्णं वन्दे जगद्गुरुम्। श्रीधरं श्रीधरानुतम् राधेयाद्यैर्नुतं हरिम् राधाविडम्बनासक्तम् कृष्णं वन्दे जगद्गुरुम्। हृषीकेशं विषावासम् विशदं भवरोगिणाम् तुषाराद्रिसुतावन्द्यम् कृष्णं वन्दे जगद्गुरुम्। पद्मनाभं पद्मनेत्रम् पद्माहृतपद्मबम्भरम् अध्यात्ममुरलीलोकम् कृष्णं वन्दे जगद्गुरुम्। दामोदरं श्यामलाङ्गम् सोमसूर्यविलोचनम् चामीकराम्बरधरम् कृष्णं वन्दे जगद्गुरुम्। सङ्कर्षणं वेङ्कटेशम् ओङ्काराकारमव्ययम् शङ्खचक्रगदापाणिम् कृष्णं वन्दे जगद्गुरुम्। वासुदेवं व्यासनुतम् भासुराभरणोज्ज्वलम् दासपोषणसंसक्तम् कृष्णं वन्दे जगद्गुरुम्। प्रद्युम्नमाम्नानमयनम् सद्योतनमयार्चितम् वैद्यनाथं प्रपञ्चास्यम् कृष्णं वन्दे जगद्गुरुम्। अनिरुद्धं ध्रुवनुतम् शुद्धसङ्कलमव्ययम् शुद्धब्रह्मानन्दरूपम् कृष्णं वन्दे जगद्गुरुम्। नरोत्तमं पुराणेशम् मुरदानववैरिणम् करुणावर्णावासम् कृष्णं वन्दे जगद्गुरुम्। अधोक्षजं सुधालापम् भुवमानसवासिनम् आधिकानुग्रहं रक्षम् कृष्णं वन्दे जगद्गुरुम्। नारसिंहं दारुणास्यम् श्रीराम्बुधिनिकेतनम् वीराग्रीसरमानन्दम् कृष्णं वन्दे जगद्गुरुम्। अच्युतं कच्छपाकार उज्ज्वलं कुण्डलोज्ज्वलम् सच्चिदानन्दवीर्याढ्यम्। कृष्णं वन्दे जगद्गुरुम्। जनार्दनं घनाकारं सनातनतमं विभुं विनायकपतिं नाथं कृष्णं वन्दे जगद्गुरुम्। उपेन्द्रनिन्द्रावरजं कपीन्द्रनुतविग्रहं कविं पुराणपुरुषं कृष्णं वन्दे जगद्गुरुम्। हरिं सुरासुरनुतं दुरालोकदुरीक्षणं परेशं मुरसंहारं कृष्णं वन्दे जगद्गुरुम्। श्रीकृष्णं गोकुलावासं साकेतपुरवासिनम् आकाशकालादिदृग्रूपं कृष्णं वन्दे जगद्गुरुम्। कृष्णस्तोत्रं चतुर्विंशे एतत् सन्नागमगर्भितम् यः पठेत् प्रातरुत्थाय सर्वपापैः प्रमुच्यते। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। केशवं केशिमथनं वासुकेर्नागसायिनम् रासक्रीडाविलासाढ्यम् कृष्णं वन्दे जगद्गुरुम्। नारायणं नरहरिं नारदादिभिरर्चितम् तारकं भवबन्धानां कृष्णं वन्दे जगद्गुरुम्। माधवं मथुरावासं भूधरोद्धारकं विभुम् आधारं सर्वभूतानां कृष्णं वन्दे जगद्गुरुम्। गोविन्दमिन्दुवदनं श्रीवन्द्यचरणाम्बुजम् नवेन्दिवरसङ्कासं कृष्णं वन्दे जगद्गुरुम्। विष्णुमुष्णीषभूषाढ्यं जिष्णुदानवमर्दनम् तृष्णाभयप्रभेत्तारं कृष्णं वन्दे जगद्गुरुम्। मधुसूदनं विधिनुतं बुधमानसवासितम् दधिचूरं महाभागं कृष्णं वन्दे जगद्गुरुम्। त्रिविक्रमं त्रिलोकेशं भवदादिविजयर्ज्ञुतम् कविं पुराणपुरुषं कृष्णं वन्दे जगद्गुरुम्। वामनं श्रीमदाकारं कामितार्थफलप्रदम् रामानुजं सामलोलं कृष्णं वन्दे जगद्गुरुम्। श्रीधरं श्रीधरानुतं राधेयाद्यैर्नुतं हरिं राधाविडम्बनासक्तं कृष्णं वन्दे जगद्गुरुम्। हृषीकेशं विषावासं विशदं भवरोगिणाम् तुषाराद्रिसुतावन्द्यं कृष्णं वन्दे जगद्गुरुम्। पद्मनाभं पद्मनेत्रं पद्माहृतपद्मबम्भरम् अध्यात्ममुरलीलोकम् कृष्णं वन्दे जगद्गुरुम्। दामोदरं श्यामलाङ्गम् सोमसूर्यविलोचनम् चामीकराम्बरधरम् कृष्णं वन्दे जगद्गुरुम्। सङ्कर्षणं वेङ्कटेशम् ओङ्काराकारमव्ययम् शङ्खचक्रगदापाणिम् कृष्णं वन्दे जगद्गुरुम्। वासुदेवं व्यासनुतम् भासुराभरणोज्ज्वलम् दासपोषणसंसक्तम् कृष्णं वन्दे जगद्गुरुम्। प्रद्युम्नमाम्नानमयनम् सद्योतनमयार्चितम् वैद्यनाथं प्रपञ्चास्यम् कृष्णं वन्दे जगद्गुरुम्। अनिरुद्धं ध्रुवनुतम् शुद्धसङ्कलमव्ययम् शुद्धब्रह्मानन्दरूपम् कृष्णं वन्दे जगद्गुरुम्। नरोत्तमं पुराणेशम् मुरदानववैरिणम् करुणावर्णावासम् कृष्णं वन्दे जगद्गुरुम्। अधोक्षजं सुधालापम् भुवमानसवासिनम् आधिकानुग्रहं रक्षम् कृष्णं वन्दे जगद्गुरुम्। नारसिंहं दारुणास्यम्। क्षीराम्बुधिनिकेतनम् वीराग्रीसरमानन्दम् कृष्णं वन्दे जगद्गुरुम्। अच्युतं कच्छपाकार उज्ज्वलं कुण्डलोज्ज्वलम् सच्चिदानन्दवीर्याढ्यम् कृष्णं वन्दे जगद्गुरुम्। जनार्दनं घनाकारम् सनातनतमं विभुम् विनायकपतिं नाथम् कृष्णं वन्दे जगद्गुरुम्। उपेन्द्रनिन्द्रावरजम् कपीन्द्रनुतविग्रहम् कविं पुराणपुरुषम् कृष्णं वन्दे जगद्गुरुम्। हरिं सुरासुरनुतम् दुरालोकदुरीक्षणम् परेशं मुरसंहारम् कृष्णं वन्दे जगद्गुरुम्। श्रीकृष्णं गोकुलावासम् साकेतपुरवासिनम् आकाशकालादिदृग्रूपम् कृष्णं वन्दे जगद्गुरुम्। कृष्णस्तोत्रं चतुर्विंशे एतत् सन्नागमगर्भितम् यः पठेत् प्रातरुत्थाय सर्वपापैः प्रमुच्यते। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। केशवं केशिमथनम् वासुकेर्नागसायिनम् रासक्रीडाविलासाढ्यम् कृष्णं वन्दे जगद्गुरुम्। नारायणं नरहरिं नारदादिभिरर्चितम् तारकं भवबन्धानां कृष्णं वन्दे जगद्गुरुम्। माधवं मथुरावासं भूधरोद्धारकं विभुम् आधारं सर्वभूतानां कृष्णं वन्दे जगद्गुरुम्। गोविन्दमिन्दुवदनं श्रीवन्द्यचरणाम्बुजम् नवेन्दिवरसङ्कासं कृष्णं वन्दे जगद्गुरुम्। विष्णुमुष्णीषभूषाढ्यम् जिष्णुदानवमर्दनम् तृष्णाभयप्रभेत्तारम् कृष्णं वन्दे जगद्गुरुम्। मधुसूदनं विधिनुतम् बुधमानसवासितम् दधिचूरं महाभागम् कृष्णं वन्दे जगद्गुरुम्। त्रिविक्रमं त्रिलोकेशम् भवदादिविजयर्ज्ञुतम् कविं पुराणपुरुषम् कृष्णं वन्दे जगद्गुरुम्। वामनं श्रीमदाकारम् कामितार्थफलप्रदम् रामानुजं सामलोलम् कृष्णं वन्दे जगद्गुरुम्। श्रीधरं श्रीधरानुतम् राधेयाद्यैर्नुतं हरिम् राधाविडम्बनासक्तम् कृष्णं वन्दे जगद्गुरुम्। हृषीकेशं विषावासम् विशदम् भवरोगिणाम् तुषाराद्रिसुतावन्द्यम् कृष्णं वन्दे जगद्गुरुम्। पद्मनाभं पद्मनेत्रम् पद्माहृतपद्मबम्भरम् अध्यात्ममुरलीलोकम् कृष्णं वन्दे जगद्गुरुम्। दामोदरं श्यामलाङ्गम् सोमसूर्यविलोचनम् चामीकराम्बरधरम् कृष्णं वन्दे जगद्गुरुम्। सङ्कर्षणं वेङ्कटेशम् ओङ्काराकारमव्ययम् शङ्खचक्रगदापाणिम् कृष्णं वन्दे जगद्गुरुम्। वासुदेवं व्यासनुतम् भासुराभरणोज्ज्वलम् दासपोषणसंसक्तम् कृष्णं वन्दे जगद्गुरुम्। प्रद्युम्नमाम्नानमयनम् सद्योतनमयार्चितम् वैद्यनाथम् प्रपञ्चास्यम् कृष्णं वन्दे जगद्गुरुम्। अनिरुद्धम् ध्रुवनुतम् शुद्धसङ्कलमव्ययम् शुद्धब्रह्मानन्दरूपम् कृष्णं वन्दे जगद्गुरुम्। नरोत्तमम् पुराणेशम् मुरदानववैरिणम् करुणावर्णावासम्। कृष्णं वन्दे जगद्गुरुम्। अधोक्षजं सुधालापं भुवमानसवासिनम् अधिकानुग्रहं रक्षं कृष्णं वन्दे जगद्गुरुम्। नारसिंहं दारुणास्यं श्रीराम्बुधिनिकेतनम् वीराग्रीसरमानन्दम् कृष्णं वन्दे जगद्गुरुम्। अच्युतं कच्छपाकार उज्ज्वलं कुण्डलोज्ज्वलम् सच्चिदानन्दवीर्याढ्यम् कृष्णं वन्दे जगद्गुरुम्। जनार्दनं घनाकारम् सनातनतमं विभुम् विनायकपतिं नाथम् कृष्णं वन्दे जगद्गुरुम्। उपेन्द्रनिन्द्रावरजम् कपीन्द्रनुतविग्रहम् कविं पुराणपुरुषम् कृष्णं वन्दे जगद्गुरुम्। हरिं सुरासुरनुतम् दुरालोकदुरीक्षणम् परेशं मुरसंहारम् कृष्णं वन्दे जगद्गुरुम्। श्रीकृष्णं गोकुलावासम् साकेतपुरवासिनम् आकाशकालादिदृग्रूपम् कृष्णं वन्दे जगद्गुरुम्। कृष्णस्तोत्रं चतुर्विंशे एतत् सन्नागमगर्भितम् य पठेत् प्रातरुत्थाय सर्वपापैः प्रमुच्यते। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। केशवं केशिमथनम् वासुकेर्नागसायिनम् रासक्रीडाविलासाढ्यम् कृष्णं वन्दे जगद्गुरुम्। नारायणं नरहरिम् नारदादिभिरर्चितम् तारकं भवबन्धानाम् कृष्णं वन्दे जगद्गुरुम्। माधवं मथुरावासम् भूधरोद्धारकं विभुम् आधारं सर्वभूतानां कृष्णं वन्दे जगद्गुरुम्। गोविन्दमिन्दुवदनम् श्रीवन्द्यचरणाम्बुजम् नवीन्दीवरसङ्कासम् कृष्णं वन्दे जगद्गुरुम्। विष्णुमुष्णीषभूषाढ्यम् जिष्णुदानवमर्दनम् तृष्णाभयप्रभेत्तारम् कृष्णं वन्दे जगद्गुरुम्। मधुसूदनं विधिनुतम् बुधमानसवासितम् दधिचूरं महाभागम् कृष्णं वन्दे जगद्गुरुम्। त्रिविक्रमं त्रिलोकेशम् भवदादिविजयर्ज्ञुतम् कविं पुराणपुरुषम् कृष्णं वन्दे जगद्गुरुम्। वामनं श्रीमदाकारम् कामितार्थफलप्रदम् रामानुजं सामलोलम् कृष्णं वन्दे जगद्गुरुम्। श्रीधरं श्रीधरानुतम् राधेयाद्यैर्नुतं हरिम् राधाविडम्बनासक्तम् कृष्णं वन्दे जगद्गुरुम्। ऋषिकेशं विषावासम् विशदम् भवरोगिणाम् तुषाराद्रिसुतावञ्जम् कृष्णं वन्दे जगद्गुरुम्। पद्मनाभं पद्मनेत्रम् पद्माहृतपद्मबम्भरम् अध्यात्ममुरलीलोतम् कृष्णं वन्दे जगद्गुरुम्। दामोदरं श्यामलाङ्गम् सोमसूर्यविलोचनम् चामीकराम्बरधरम् कृष्णं वन्दे जगद्गुरुम्। सङ्कर्षणं वेङ्कटेशम् ओङ्काराकारमव्ययम् शङ्खचक्रगदापाणिम् कृष्णं वन्दे जगद्गुरुम्। वासुदेवं व्यासनुतम् भासुराभरणोज्ज्वलम् दासपोषणसंसक्तम् कृष्णं वन्दे जगद्गुरुम्। प्रद्युम्नमाम्नानमयनम् सद्योतनमयार्चितम् वैद्यनाथं प्रपञ्चास्यम् कृष्णं वन्दे जगद्गुरुम्। अनिरुद्धं ध्रुवनुतम्। शुद्धसङ्कलमव्ययम् शुद्धब्रह्मानन्दरूपम् कृष्णं वन्दे जगद्गुरुम्। नरोत्तमं पुराणेशं मुरदानववैरिणम् करुणावर्णावासं कृष्णं वन्दे जगद्गुरुम्। अधोक्षजं सुधालापं भुवमानसवासिनम् अधिकानुग्रहं रक्षं कृष्णं वन्दे जगद्गुरुम्। नारसिंहं दारुणास्यं श्रीराम्बुधिनिकेतनम् वीराग्रीसरमानन्दम् कृष्णं वन्दे जगद्गुरुम्। अच्युतं कच्छपाकार उज्ज्वलं कुण्डलोज्ज्वलम् सच्चिदानन्दवीर्याढ्यम् कृष्णं वन्दे जगद्गुरुम्। जनार्दनं घनाकारम् सनातनतमं विभुम् विनायकपतिं नाथम् कृष्णं वन्दे जगद्गुरुम्। उपेन्द्रनिन्द्रावरजम् कपीन्द्रनुतविग्रहम् कविं पुराणपुरुषम् कृष्णं वन्दे जगद्गुरुम्। हरिं सुरासुरनुतम् दुरालोकदुरीक्षणम् परेशं मुरसंहारम् कृष्णं वन्दे जगद्गुरुम्। श्रीकृष्णं गोकुलावासम् साकेतपुरवासिनम् आकाशकालादिदृग्रूपम् कृष्णं वन्दे जगद्गुरुम्। कृष्णस्तोत्रं चतुर्विंशे एतत् सन्नागमगर्भितम् यः पठेत् प्रातरुत्थाय सर्वपापैः प्रमुच्यते। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। केशवं केशिमथनम् वासुकेर्नागसायिनम् रासक्रीडाविलासाढ्यम् कृष्णं वन्दे जगद्गुरुम्। नारायणं नरहरिं नारदादिभिरर्चितम् तारकं भवबन्धानां कृष्णं वन्दे जगद्गुरुम्। माधवं मथुरावासं भूधरोद्धारकं विभुम् आधारं सर्वभूतानां कृष्णं वन्दे जगद्गुरुम्। गोविन्दमिन्दुवदनं श्रीवन्द्यचरणाम्बुजम् नवीन्दिवरसङ्कासं कृष्णं वन्दे जगद्गुरुम्। विष्णुमुष्णीषभूषाढ्यम् जिष्णुदानवमर्दनम् तृष्णाभयप्रभेत्तारम् कृष्णं वन्दे जगद्गुरुम्। मधुसूदनं विधिनुतम् बुधमानसवासितम् दधिचूरं महाभागम् कृष्णं वन्दे जगद्गुरुम्। त्रिविक्रमं त्रिलोकेशं भवदादिविजयर्ज्ञुतम् कविं पुराणपुरुषं कृष्णं वन्दे जगद्गुरुम्। वामनं श्रीमदाकारम् कामितार्थफलप्रदम् रामानुजं सामलोलम् कृष्णं वन्दे जगद्गुरुम्। श्रीधरं श्रीधरानुतम् राधेयाद्यैर्नुतं हरिम् राधाविडम्बनासक्तम् कृष्णं वन्दे जगद्गुरुम्। हृषीकेशं विषावासं विशदं भवरोगिणाम् तुषाराद्रिसुतावन्द्यम् कृष्णं वन्दे जगद्गुरुम्। पद्मनाभं पद्मनेत्रम् पद्माहृतपद्मबम्भरम् अध्यात्ममुरलीलोतम् कृष्णं वन्दे जगद्गुरुम्। दामोदरं श्यामलाङ्गम् सोमसूर्यविलोचनम् चामीकराम्बरधरम् कृष्णं वन्दे जगद्गुरुम्। सङ्कर्षणं वेङ्कटेशम् ओङ्काराकारमव्ययम् शङ्खचक्रगदापाणिम् कृष्णं वन्दे जगद्गुरुम्। वासुदेवं व्यासनुतम् भासुराभरणोज्ज्वलम् दासपोषणसंसक्तम्। कृष्णं वन्दे जगद्गुरुम्। प्रद्युम्नमाम्नानमयनम् सद्योतनमयार्चितम् वैद्यनाथं प्रपञ्चास्यम् कृष्णं वन्दे जगद्गुरुम्। अनिरुद्धं ध्रुवनुतम् शुद्धसङ्कलमव्ययम् शुद्धब्रह्मानन्दरूपम् कृष्णं वन्दे जगद्गुरुम्। नरोत्तमं पुराणेशम् मुरदानववैरिणम् करुणावर्णावासम् कृष्णं वन्दे जगद्गुरुम्। अधोक्षजं सुधालापम् भुवमानसवासिनम् आधिकानुग्रहं रक्षम् कृष्णं वन्दे जगद्गुरुम्। नारसिंहं दारुणास्यम् श्रीराम्बुधिनिकेतनम् वीराग्रीसरमानन्दम् कृष्णं वन्दे जगद्गुरुम्। अच्युतं कच्छपाकार उज्ज्वलं कुण्डलोज्ज्वलम् सच्चिदानन्दवीर्याढ्यम् कृष्णं वन्दे जगद्गुरुम्। जनार्दनं घनाकारम् सनातनतमं विभुम् विनायकपतिं नाथम् कृष्णं वन्दे जगद्गुरुम्। उपेन्द्रनिन्द्रावरजम् कपीन्द्रनुतविग्रहम् कविं पुराणपुरुषम् कृष्णं वन्दे जगद्गुरुम्। हरिं सुरासुरनुतम् दुरालोकदुरीक्षणम् परेशं मुरसंहारम् कृष्णं वन्दे जगद्गुरुम्। श्रीकृष्णं गोकुलावासम् साकेतपुरवासिनम् आकाशकालादिदृग्रूपम् कृष्णं वन्दे जगद्गुरुम्। कृष्णस्तोत्रं चतुर्विंशे एतत् सन्नागमगर्भितम् यः पठेत् प्रातरुत्थाय सर्वपापैः प्रमुच्यते। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। केशवं केशिमथनम् वासुकेर्नागसायिनम् रासक्रीडाविलासाढ्यम् कृष्णं वन्दे जगद्गुरुम्। नारायणं नरहरिं नारदादिभिरर्चितम् तारकं भवबन्धानां कृष्णं वन्दे जगद्गुरुम्। माधवं मथुरावासं भूधरोद्धारकं विभुम् आधारं सर्वभूतानां कृष्णं वन्दे जगद्गुरुम्। गोविन्दमिन्दुवदनं श्रीवन्द्यचरणाम्बुजम् नवीन्दिवरसङ्कासं कृष्णं वन्दे जगद्गुरुम्। विष्णुमुष्णीषभूषाढ्यम् जिष्णुदानवमर्दनम् तृष्णाभयप्रभेत्तारम् कृष्णं वन्दे जगद्गुरुम्। मधुसूदनं विधिनुतम् बुधमानसवासितम् दधिचूरं महाभागम् कृष्णं वन्दे जगद्गुरुम्। त्रिविक्रमं त्रिलोकेशं भवदादिविजयर्ज्ञुतम् कविं पुराणपुरुषम् कृष्णं वन्दे जगद्गुरुम्। वामनं श्रीमदाकारम् कामितार्थफलप्रदम् रामानुजं सामलोलम् कृष्णं वन्दे जगद्गुरुम्। श्रीधरं श्रीधरानुतम् राधेयाद्यैर्नुतं हरिम् राधाविडम्बनासक्तम् कृष्णं वन्दे जगद्गुरुम्। हृषीकेशं विषावासम् विशदं भवरोगिणाम् तुषाराद्रिसुतावन्द्यम् कृष्णं वन्दे जगद्गुरुम्। पद्मनाभं पद्मनेत्रम् पद्माहृतपद्मबम्भरम् अध्यात्ममुरलीलोतम् कृष्णं वन्दे जगद्गुरुम्। दामोदरं श्यामलाङ्गम् सोमसूर्यविलोचनम् चामीकराम्बरधरम् कृष्णं वन्दे जगद्गुरुम्। सङ्कर्षणं वेङ्कटेशम्। ओङ्काराकारमव्ययम् शङ्खचक्रगदापाणिम् कृष्णम् वन्दे जगद्गुरुम् वासुदेवम् व्यासनुतम् भासुराभरणोज्ज्वलम् दासपोषणसंसक्तम् कृष्णम् वन्दे जगद्गुरुम् प्रद्युम्नमाम्नानमयनम् सद्योतनमयार्चितम् वैद्यनाथम् प्रपञ्चास्यम् कृष्णम् वन्दे जगद्गुरुम् अनिरुद्धम् ध्रुवनुतम् शुद्धसङ्कलमव्ययम् शुद्धब्रह्मानन्दरूपम् कृष्णम् वन्दे जगद्गुरुम् नरोत्तमम् पुराणेशम् मुरदानववैरिणम् करुणावर्णावासम् कृष्णम् वन्दे जगद्गुरुम् अधोक्षजम् सुधालापम् भुवमानसवासिनम् अधिकानुग्रहम् रक्षम् कृष्णम् वन्दे जगद्गुरुम् नारसिंहम् दारुणास्यम् श्रीराम्बुधिनिकेतनम् वीराग्रीसरमानन्दम् कृष्णम् वन्दे जगद्गुरुम् अच्युतम् कच्छपाकार उज्ज्वलम् कुण्डलोज्ज्वलम् सच्चिदानन्दवीर्याढ्यम् कृष्णम् वन्दे जगद्गुरुम् जनार्दनम् घनाकारम् सनातनतमम् विभुम् विनायकपतिम् नाथम् कृष्णम् वन्दे जगद्गुरुम् उपेन्द्रनिन्द्रावरजम् कपीन्द्रनुतविग्रहम् कविम् पुराणपुरुषम् कृष्णम् वन्दे जगद्गुरुम् हरिम् सुरासुरनुतम् दुरालोकन्दुरीक्षणम् परेशम् मुरसंहारम् कृष्णम् वन्दे जगद्गुरुम् श्रीकृष्णम् गोकुलावासम् साकेतपुरवासिनम् आकाशकालादिदृग्रूपम् कृष्णम् वन्दे जगद्गुरुम् कृष्णस्तोत्रम् चतुर्विंशे एतत् सन्नागमगर्भितम् या पठेत् प्रातरुत्थाय सर्वपापैः प्रमुच्यते। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। केशवम् केशिमथनम् वासुकेर्नागसायिनम् रासक्रीडाविलासाढ्यम् कृष्णम् वन्दे जगद्गुरुम् नारायणम् नरहरिम् नारदादिभिरर्चितम् तारकम् भवबन्धानाम् कृष्णम् वन्दे जगद्गुरुम् माधवम् मथुरावासम् भूधरोद्धारकम् विभुम् आधारम् सर्वभूतानाम् कृष्णम् वन्दे जगद्गुरुम् गोविन्दमिन्दुवदनम् श्रीवन्द्यचरणाम्बुजम् नवीन्दिवरसङ्कासम् कृष्णम् वन्दे जगद्गुरुम् विष्णुमुष्णीषभूषाढ्यम् जिष्णुदानवमर्दनम् तृष्णाभयप्रभेत्तारम् कृष्णम् वन्दे जगद्गुरुम् मधुसूदनम् विधिनुतम् बुधमानसवासितम् दधिचूरम् महाभागम् कृष्णम् वन्दे जगद्गुरुम् त्रिविक्रमम् त्रिलोकेशम् भवदादिविजयर्ज्ञुतम् कविम् पुराणपुरुषम् कृष्णम् वन्दे जगद्गुरुम् वामनम् श्रीमदाकारम् कामितार्थफलप्रदम् रामानुजम् सामलोलम् कृष्णम् वन्दे जगद्गुरुम् श्रीधरम् श्रीधरानुतम् राधेयाद्यैर्नुतम् हरिम् राधाविडम्बनासक्तम् कृष्णम् वन्दे जगद्गुरुम् हृषीकेशम् विषावासम् विशदम् भवरोगिणाम् तुषाराद्रिसुतावन्द्यम् कृष्णम् वन्दे जगद्गुरुम् पद्मनाभम् पद्मनेत्रम् पद्माहृतपद्मबम्भरम् अध्यात्ममुरलीलोतम्। कृष्णं वन्दे जगद्गुरुम्। दामोदरं श्यामलाङ्गं सोमसूर्यविलोचनम् चामीकराम्बरधरं कृष्णं वन्दे जगद्गुरुम्। सङ्कर्षणं वेङ्कटेशम् ओङ्काराकारमव्ययम् शङ्खचक्रगदापाणिम् कृष्णं वन्दे जगद्गुरुम्। वासुदेवं व्यासनुतम् भासुराभरणोज्ज्वलम् दासपोषणसंसक्तम् कृष्णं वन्दे जगद्गुरुम्। प्रद्युम्नमाम्नानमयनम् सद्योतनमयार्चितम् वैद्यनाथम् प्रपञ्चास्यम् कृष्णं वन्दे जगद्गुरुम्। अनिरुद्धम् ध्रुवनुतम् शुद्धसङ्कलमव्ययम् शुद्धब्रह्मानन्दरूपम् कृष्णं वन्दे जगद्गुरुम्। नरोत्तमम् पुराणेशम् मुरदानववैरिणम् करुणावर्णावासम् कृष्णं वन्दे जगद्गुरुम्। अधोक्षजम् सुधालापम् भुवमानसवासिनम् आधिकानुग्रहम् रक्षम् कृष्णं वन्दे जगद्गुरुम्। नारसिंहम् दारुणास्यम् श्रीराम्बुधिनिकेतनम् वीराग्रीसरमानन्दम् कृष्णं वन्दे जगद्गुरुम्। अच्युतम् कच्छपाकार उज्ज्वलम् कुण्डलोज्ज्वलम् सच्चिदानन्दवीर्याढ्यम् कृष्णं वन्दे जगद्गुरुम्। जनार्दनम् घनाकारम् सनातनतमम् विभुम् विनायकपतिम् नाथम् कृष्णं वन्दे जगद्गुरुम्। उपेन्द्रनिन्द्रावरजम् कपीन्द्रनुतविग्रहम् कविम् पुराणपुरुषम् कृष्णं वन्दे जगद्गुरुम्। हरिं सुरासुरनुतम् दुरालोकदुरीक्षणम् परेशं मुरसंहारम् कृष्णं वन्दे जगद्गुरुम्। श्रीकृष्णं गोकुलावासम् साकेतपुरवासिनम् आकाशकालादिदृग्रूपम् कृष्णं वन्दे जगद्गुरुम्। कृष्णस्तोत्रम् चतुर्विंशे एतत् सन्नागमगर्भितम् य पठेत् प्रातरुत्थाय सर्वपापैः प्रमुच्यते। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। केशवं केशिमथनम् वासुकेर्नागसायिनम् रासक्रीडाविलासाढ्यम् कृष्णं वन्दे जगद्गुरुम्। नारायणं नरहरिं नारदादिभिरर्चितम् तारकं भवबन्धानां कृष्णं वन्दे जगद्गुरुम्। माधवं मथुरावासं भूधरोद्धारकं विभुम् आधारं सर्वभूतानां कृष्णं वन्दे जगद्गुरुम्। गोविन्दमिन्दुवदनं श्रीवन्द्यचरणाम्बुजम् नवीन्दिवरसङ्कासं कृष्णं वन्दे जगद्गुरुम्। विष्णुमुष्णीषभूषाढ्यम् जिष्णुदानवमर्दनम् तृष्णाभयप्रभेत्तारम् कृष्णं वन्दे जगद्गुरुम्। मधुसूदनं विधिनुतम् बुधमानसवासितम् दधिचूरं महाभागम् कृष्णं वन्दे जगद्गुरुम्। त्रिविक्रमं त्रिलोकेशम् भवदादिविजयर्ज्ञुतम् कविं पुराणपुरुषम् कृष्णं वन्दे जगद्गुरुम्। वामनं श्रीमदाकारम् कामितार्थफलप्रदम् रामानुजं सामलोलम् कृष्णं वन्दे जगद्गुरुम्। श्रीधरं श्रीधरानुतम् राधेयाद्यैर्नुतं हरिम् राधाविडम्बनासक्तम् कृष्णं वन्दे जगद्गुरुम्। ऋषिकेशं विशावासम्। विशदम् भवरोगिणाम् तुषाराद्रिसुतावन्द्यम् कृष्णम् वन्दे जगद्गुरुम् पद्मनाभम् पद्मनेत्रम् पद्माहृतपद्मबम्भरम् अध्यात्ममुरलीलोकम् कृष्णम् वन्दे जगद्गुरुम् दामोदरम् श्यामलाङ्गम् सोमसूर्यविलोचनम् सामीकराम्बरधरम् कृष्णम् वन्दे जगद्गुरुम् सङ्कर्षणम् वेङ्कटेशम् ओङ्काराकारमव्ययम् शङ्खचक्रगदापाणिम् कृष्णम् वन्दे जगद्गुरुम् वासुदेवम् व्यासनुतम् भासुराभरणोज्ज्वलम् दासपोषणसंसक्तम् कृष्णम् वन्दे जगद्गुरुम् प्रद्युम्नमाम्नानमयनम् सद्योतनमयार्चितम् वैद्यनाथम् प्रपञ्चास्यम् कृष्णम् वन्दे जगद्गुरुम् अनिरुद्धम् ध्रुवनुतम् शुद्धसङ्कलमव्ययम् शुद्धब्रह्मानन्दरूपम् कृष्णम् वन्दे जगद्गुरुम् नरोत्तमम् पुराणेशम् मुरदानववैरिणम् करुणावर्णावासम् कृष्णम् वन्दे जगद्गुरुम् अधोक्षजम् सुधालापम् भुवमानसवासिनम् आधिकानुग्रहम् रक्षम् कृष्णम् वन्दे जगद्गुरुम् नारसिंहम् दारुणास्यम् श्रीराम्बुधिनिकेतनम् वीराग्रीसरमानन्दम् कृष्णम् वन्दे जगद्गुरुम् अच्युतम् कच्छपाकार उज्ज्वलम् कुण्डलोज्ज्वलम् सच्चिदानन्दवीर्याढ्यम् कृष्णम् वन्दे जगद्गुरुम् जनार्दनम् घनाकारम् सनातनतमम् विभुम् विनायकपतिम् नाथम् कृष्णम् वन्दे जगद्गुरुम् उपेन्द्रनिन्द्रावरजम् कपीन्द्रनुतविग्रहम् कविम् पुराणपुरुषम् कृष्णम् वन्दे जगद्गुरुम् हरिम् सुरासुरनुतम् दुरालोकदुरीक्षणम् परेशम् मुरसंहारम् कृष्णम् वन्दे जगद्गुरुम् श्रीकृष्णम् गोकुलावासम् साकेतपुरवासिनम् आकाशकालादिदृग्रूपम् कृष्णम् वन्दे जगद्गुरुम् कृष्णस्तोत्रम् चतुर्विंशे एतत् सन्नागमगर्भितम् या पठेत् प्रातरुत्थाय सर्वपापैः प्रमुच्यते। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः।